मित्रों नमः संस्कृताय। मैं शिव मिश्र केंद्रीय संस्कृत विश्वविद्यालय लक्ष्मणपुर परिसर से शास्त्री शिव मिश्र यूट्यूब समूह में आप लोगों का हार्दिक स्वागत अभिनंदन करता हूं। आज मैं आप लोगों के समक्ष DSSB के कुछ क्वेश्चन को लेकर के आया हूं, जो संस्कृत के कुछ क्वेश्चंस हैं, जो प्रश्न हैं, जो कि प्रायशः सभी प्रतियोगी परीक्षाओं में पूछे जाते हैं। तो आज हम उनको देखते हैं। जैसे चक्रपाणि ही, जो पहला क्वेश्चन है, चक्रपाणि ही इत्यत्र समासः भवति बहुव्रीहि। चक्षुर्हीनः इत्यस्य विग्रहः भवति चक्षुभ्यां हीनः इति चक्षुर्हीनः। यथैव इत्यस्य संधिविच्छेदः यथा धन एव यति यथैव इति अथैव। पितरौ इत्यत्र विग्रहः भवति माता च पिता च। नमः इत्यस्मिन् योगे विभक्ति भवति नमः स्वस्ति स्वाहा स्वधा अलंग वषड् योगाच् एभिर्योगे चतुर्थी। क्रियाधारः कारकं कथ्यते अधिकरणम्। ततचित्रम् इत्यत्र कः संधिः अच्युत्व संधि विद्यते। अष्टानाम् अध्यायानां समाहारः इत्यत्र समासः भवति अष्टाध्यायी। बलिं भिक्षते वसुधाम् इत्यस्मिन् कर्म संज्ञा केन सूत्रेण भवति अकथितं च। निरः रसः निररसः इत्यत्र संधियुक्तं पदं नीरसः। ध्रुवम् अपाये अपादानम् इत्यत्र अपायो नाम किं विश्लेषः। कः अयं भवति कोऽयं। घनश्यामः इत्यत्र समासः भवति कर्मधारः समासः। न उपयोगी इत्यस्य समासः भवति अनुपयोगी। क्रियायाः सम्पादकः कः कथ्यते कर्ता। क्रियाजनकत्वं कार्यकत्वम् इति अपि कथितुं शक्यते। जनिकर्तुः प्रकृतिः इति सूत्रेण विभक्ति प्रयुज्यते पंचमी। अधि हरिः इत्यत्र समासः भवति अव्ययीभावः। सूर्योदय इत्यस्मिन् पदे संधि अस्ति गुणसन्धि। बालकाः तत्र अत्र केन सूत्रेण विग्रहस्य स्थाने स भवति विसर्जनीयस्य सः। संस्कृते कारकाणि कति विधानि षड्विधानि। कारकाणि षट् इति अपि कथितुं शक्नुमः। उचितविकल्पेन रिक्तस्थानं पूरयन्तु। अस्य वर्णः अपि कृषडः कर्म अपि कृषडम्। इस अर्थात अस्य वर्णः अपि, इसका वर्ण भी कृषड है और कार्य भी कृषड है, जो कर्म है वो भी कृषड है। दृश्य धातोः तुमुन प्रत्यये किम रूपम भवति द्रष्टुम। छात्रैः गुरूणां वचनानि सदैव श्रोतव्यानि। अत्र कोष्ठक प्रदत्तस्य प्रकृति प्रत्ययो विभज्य उचितम् उत्तरं चिनुत श्रुतव्यत्। यत् पदं परिवर्तितं न भवति तदव्ययम् इति अव्ययलक्षणम्। एतासु कस्मिन् पूर्णतया संघटते सर्वलिङ्गवचनविभक्तिषु। निधातोः ल्युट् प्रत्यये रूपं भवति नयनम्। अधि ईधन ल्यप इत्यस्य संयोगः भवति अधीत्य। जीर्णः इत्यत्र कः प्रत्ययः अक्त प्रत्ययः। शुष् धातो अक्तवतु प्रत्यये पुल्लिंगे रूपं भवति शुष्कवान्। राजा प्रज्ञा प्रयत्नेन पालधन अनीयर। अत्र कोष्ठक प्रदत्त पदस्य प्रकृति प्रत्ययौ संयोज्य उचितम् उत्तरं चिनुत पालनीया। पालधन अनियर, उसका क्या होगा पालनीया।
रामशब्दः शब्दस्य तृतीयैकवचने रूपं भवति रामेण। उचितेन अव्ययेन रिक्तस्थानं पूरयन्तु। वयम् अद्य नाटकं पश्यामः। वयम् अद्य नाटकं पश्यामः। हरिशब्दस्य सप्तमैकवचने रूपं भवति हरौ। उचितपदेन रिक्तस्थानं पूरयन्तु। सः बाल्यात् एव वृद्धोपसेवी विनयशीलश्च अस्ति। वह बाल्यकाल से ही वृद्धों की सेवा और वृद्धसेवी और विनयशील है। पश्य अत्र मालागारः खनित्रेण भूमिं खनति बीजंच वपति। देखो, यहाँ मालाकार क्या कर रहा है? खनित्रेण भूमि को क्या कर रहा है कि खोद करके भूमि को और अनाज को बोता है। यदा तदा सह जब तब वह तस्य आवरणम् अपसारयति। यदा सह तस्य आवरणम् अपसारयति तदा एव एकं भयंकरं विषधरं पश्यति। पठ धातोः सत्रि प्रत्यये सति स्त्रीलिंगे किं रूपं भवति? पठन्ति। रमा शब्दस्य चतुर्थैकवचने रूपं भवति रमायै। सत्रिस्सानचौ इत्यनयोः का संज्ञा भवति? सत्संज्ञा भवति। उचितव अव्ययपदेन रिक्तस्थानं पूरयन्तु। यथोचितं क्रियताम् इति राजादेशं श्रुत्वा सर्वे कपय अचिन्तयन्। वच धातोः अक्तप्रत्यये रूपं भवति उक्तम्। अस्मत् शब्दस्य चतुर्थैकवचने रूपं भवति मह्यम्। कोष्ठगत शब्देन उचितं रूपं निर्माय रिक्तस्थानं पूरयन्तु। कक्षायाम् 8 छात्राः सन्ति। वाच शब्दस्य प्रथमा बहुवचने किं रूपं भवति? वाचः। पथिन शब्दस्य द्वितीय बहुवचने रूपं भवति पथः। चतुर शब्दस्य षष्ठी विभक्तौ रूपं भवति चतुर्णाम्। कोष्ठागत शब्देन उचितरूपनिर्माय रिक्तस्थानं पूरयन्तु। तिस्रः बालिकाः विद्यालयं गच्छन्ति। त्री जो पद है इसको जो है प्रयोग करना है कि तिस्रः बालिकाः विद्यालयं गच्छन्ति। विदुषः शब्दस्य पंचमैकवचने रूपं भवति विदुषः। दा धातोः लट्लकारस्य प्रथमपुरुषे वचने बहुवचने रूपं भवति ददति। दा धातोः लट्लकारस्य प्रथमपुरुषे बहुवचने रूपं किं भवति? ददति। पच धातोः लृट्लकारे प्रथमपुरुष बहुवचने रूपं भवति पक्ष्यन्ति। युष्मत् शब्दस्य सप्तमी बहुवचने रूपं भवति युष्मासु। क्री धातोः विधिलिङ्गलकारस्य प्रथमपुरुषे बहुपुरुषवचने क्री धातोः विधिलिङ्गलकारस्य प्रथमपुरुषबहुवचने रूपं भवति क्रीडेयुः। दविशब्दस्य पुरडी संख्या स्त्रीलिंगे भवति द्वितीया। नदी शब्दस्य षष्ठी बहुवचने रूपं भवति नदीनाम्। अस धातोः लङ्लकारस्य उत्तमपुरुष बहुवचने रूपं भवति आस्म। शश शब्दस्य द्वितीया विभक्तौ रूपं भवति षट्। हन धातोः लोटलकारस्य मध्यमपुरुष एकवचने रूपं भवति जहि। निन्दन्तु निति निपुणाः यदि वास्तुवन्तु लक्ष्मीः समाविशतु गच्छतु वा यथेष्टं